क्लैब्यम् मास्मगमपार्थ नैतत्त्वै उपपद्यते क्षुद्रम् हृदय दौर्बल्यम् यत्त्वोत्तिष्ठ परन्तप। హైందవీ వారి ఆధ్వర్యంలో శతశ్లోక యువగీతలోని 100 భగవద్గీత శ్లోకాలను నేర్చుకునే ప్రయత్నం చేస్తున్నాము. అందులో భాగముగా 22వ రోజు 85వ శ్లోకం నుండి 88వ శ్లోకం వరకు సాధన చేద్దాము. ఓం శ్రీకృష్ణ పర ब्रह्मणे नमः। ॐ श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अनुद्वेगकरं वाक्यम् अनुद्वेगकरं वाक्यम् सत्यं प्रियहितं च यत् सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते वाङ्मयं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं सत्यं प्रियहितं च यत् अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वम् मनः प्रसादः सौम्यत्वम् मौनमात्मविनिग्रहः मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् भावसंशुद्धिरित्येतत् तपोमानसमुच्यते तपोमानसमुच्यते मनः प्रसादः सौम्यत्वम् मौनमात्मविनिग्रहः मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते भावसंशुद्धिरित्येतत् तपोमानसमुच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते दातव्यमिति यद्दानम् दातव्यमिति यद्दानम् दीयतेनुपकारिणे दीयतेनुपकारिणे देशे काले च पात्रे च देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् तद्दानं सात्विकं स्मृतम् दातव्यमिति यद्दानम्
तद्दानं दीयते नुपकारिणे दातव्यमिति यद्दानं दीयते नुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् दातव्यमिति यद्दानं दीयते नुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् दातव्यमिति यद्दानं दीयते नुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यज्ञदानः तपः कर्मा यज्ञदानतपः कर्मा नत्याज्यं कार्यमेव तत् नत्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव यज्ञो दानं तपश्चैव पावनानि मनीषिणां पावनानि मनीषिणां यज्ञदानः तपः कर्म नत्याज्यं कार्यमेव तत् यज्ञदानतपः कर्म नत्याज्यं कार्यमेव तत् रिपीट् यज्ञदानः तपः कर्म नत्याज्यं कार्यमेव तत् यज्ञदानतपः कर्म नत्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणां यज्ञो दानं तपश्चैव पावनानि मनीषिणां यज्ञदानः तपः कर्म नत्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणां यज्ञदानतपः कर्म नत्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणां